प्रिय भक्तों नमस्कार। पितृपक्ष का समय चल रहा है। मैं आपको इस वीडियो के माध्यम से पितृपक्ष में सुने जाने वाले उन सभी महत्वपूर्ण स्तोत्रों को सुनाऊंगा जिसके श्रवण करने से पितृपक्ष का संपूर्ण फल आपको प्राप्त होता है, जिसके प्रतिदिन के श्रवण से आपके पितर प्रसन्न होते हैं, उनको तृप्ति मिलती है और वे आपकी सभी इच्छाओं को पूरा कर आपको सुख संपत्ति, धन, यश, वैभव तथा वंश वृद्धि का आशीर्वाद देते हैं। आपको करना बस यह है कि आप प्रतिदिन जब भी आपको समय मिले, आप इस वीडियो को चलाकर अपने पितरों को ध्यान करते हुए इस पूरे वीडियो में दिए गए स्तोत्रों को सुनिए और इसका मनन करिए और अंत में कमेंट बॉक्स में ओम पितृभ्यो नमः लिखकर अपने पितरों की प्रसन्नता की कामना करिए, उनकी तृप्ति की कामना करिए। बोलिए ओम पितृभ्यो नमः। पितृकुल रक्षा स्तोत्र। नमः सर्वपितृभ्यश्च पितृभ्यः परमेष्ठिनः कुलस्य रक्षणार्थाय स्मरामि हृदि निश्चितम् येषां कृपाबलात् धर्मः सत्यं श्रद्धा च वर्धते ते पितरः प्रसीदन्तु रक्षां ददातु मे सदा स्वधाकार प्रियां नित्यं स्वधा भोजे महायश ते पितरः कृपालुश्च गृहं मे सुखमावहत् कुलदेवतया सार्धं पितरः सर्वदा स्थितः कुलस्य मङ्गलं कुर्युः संकटं नाशयन्तु ते ऋणत्रय विमोक्षाय पितृभ्यः प्रणतोऽस्म्यहं तेषां कृपाबलात् सर्व दुःखः दुःस्वप्ननाशनं सदा कुलहितार्थाय पितरः पार्श्वमेव नः आयुः श्रियं च धनं धान्यं प्रजां च ददतां सुखम् यत्कृतं पापकर्माणि यच्चापराधनं कृतं पितरः क्षन्तुमर्हन्तु प्रसन्ना सर्वदा सदा तृप्तिं लभन्तु पितरः श्रद्धा भक्तिर्पितेन च यज्ञदानतपोवृत्त्या रक्षां कुर्वन्तु मे सदा सर्वपितॄन् नमोऽस्तु कुलरक्षिणे तेषां प्रसादमात्रेण सर्वसम्पद् भवेत् कुले। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामहे पितृदोषप्रशान्ताय पितॄणां पावकाय च येषां प्रसादतो नित्यं वंशो दीर्घं समृद्धिकः तेषां स्मरणमात्रेण दुःखदारिद्र्यनाशनं पितॄणां दर्शनादेव रोगशोकविनाशनम् आयुः प्रज्ञा यशः कीर्तिं पुत्रपौत्रविवृद्धिकं श्राद्धदानसमाराध्या तर्पणेन प्रसन्नतः तेषां कृपाप्रसादेन सर्वसिद्धिर्विनिश्चितं नमः सर्वपितृनित्यं ब्रह्मस्वरूपिणे नमः कृपां कुरुष्व मे नित्यं रक्ष मा दुःखनाशक येषां स्मरणमात्रेण कुलवृक्षो हि पुष्यते पितरस्ते सदा रक्षा प्रीणन्या श्रद्धया ध्रुवम् नमः कुलोद्भवेशाय नमः पितृपदायिने नमस्ते लोकनाथाय नमस्ते पितृविग्रहे पितॄणां कृपया नित्यं धनधान्यसमृद्धिकं गृहसौख्यं च स्वास्थ्यं च सर्वदा लभते नरः यः पठेत् प्रातरुत्थाय श्रद्धा भक्ति समन्वितः पितृरक्षास्तवं दिव्यं तस्य दोषः प्रणश्यते। ॐ पितृभ्यो नमः।
श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तं वाहनमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तिम् इमं राजर्षयो विदुः सः कालेनेह महता योगो नष्टः परन्तपः स एवं यमया तेद्य योगो नष्टः पुरन्तप भक्तोऽसि मे सखा चेति रहस्यं ह्योतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहुनीति मे व्यतीतानि जानामि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्य एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मायामापुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वात्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्गच्छन्तः कर्मणां सिद्धिं यजन्तः इह देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां वृद्धकर्तारमव्ययम् न मां कर्माणि लिम्पन्ते न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यापि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सः युक्तः कृत्सकर्मकृत् यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृक्षालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्मः समग्रं प्रविलीयते ब्रह्मापर्णं ब्रह्म हवे ब्रह्मग्रो ब्रह्मणाहुतं ब्रह्मेव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे योग्यं योगिनः पर्युपासते ब्रह्माज्ञावर्परे यज्ञं यज्ञेनैवोपजुह्यति श्रोतादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्यति शब्दादीन् विषयानन्य
इंद्रियाग्निषु जुह्वति। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगान्नो जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रतः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणः। अपरे नियताहारः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः। यज्ञसृष्टामृतभुजो यान्ति ब्रह्म सनातनं। नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुतु सत्तमः। एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् नैवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद्यज्ञा ज्ञानज्ञः परन्तप। सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्राणिपातेन परिप्रश्नेन सेवया उपदेश्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यज्ञात्वा न पुनर्मोहमेवं याज्ञसि पाण्डव। येन भूतान्यशेषेण तक्षस्यान्मन्यथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि। यथैधांसि समृद्धोऽग्नि भस्मैसात् कुरुतेऽर्जुनः। ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं पवित्रमहि विद्यते। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते। श्रद्धां वल्लभते ज्ञानं तत्परः संयतेन्द्रियः। ज्ञानं लब्ध्वा परां शान्ति चिरेणाधिगच्छति। अज्ञश्च श्रद्धिधानश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। योगं संन्यस्तकर्माणं ज्ञानसंतृष्य संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जयः। तस्मादज्ञानसम्भूतं हस्तं ज्ञानासीनात्मनः। स्थित्वेन संशयं योगां मा तिष्ठोत्तिष्ठ भारतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे दिव्यज्ञानयोगो नाम चतुर्थोऽध्यायः। हरिः ओम्। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युज्यन्मदाश्रयः। असंशयसमग्रं मा यथा याज्ञसि शृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयो नज्ञ ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कच्चिद्यत्तति सिद्धये। यततामपि सिद्धानां कञ्चिन्मा वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खङ्मनो बुद्धिरेव च। अहङ्कार इति यं मे भिन्ना प्राकृतिरष्टधा। अपरेयमितस्तज्ज्ञा प्रकृतिं वृद्धि मे परां। जीवभूता महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहङ्कृत्सन्न्यस्य जगतः प्रभव प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जयः। मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय
प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे पौरुषं ऋषि पुण्यो गन्धः पृथिव्यां च तेजस्यास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मा सर्वभूतानां वृद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव शक्तिका भावा राजसास्तामसाश्च ये मत एवेति तान् विद्धि न त्वहं तेषु ते मये त्रिभिर्गुणमये भार्वै रैभिः सर्वमिदं जगत् मोहितं नाभिजातानि मामेभ्यः परमव्ययम् दैवीहोषा गुणमये मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमः मायया पृहतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जानः सुकृतिनोऽर्जुनः आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थ महं स च ममं प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम् अस्थितः स हि युक्तात्मा मामेवानुत्तमागतिम् बहुनां जन्मनामन्ते ज्ञानवान् प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभः कामस्तैस्तैर्हृतज्ञानः प्रपद्यन्तेऽन्यदेवतः तं तं नियमास्थाय प्रकृत्या नियतः स्वया यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्राद्धां तामेव विदधात्मयः स तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां स्तब्धवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्यक्तमनन्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजातानि लोको मामजमव्ययम् देवाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कञ्चनम् इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यन्ति ये ते ब्रह्म तद्विदुः कृत्स्नं मध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मा साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ॐ तत्सदिति
श्रीमद्भगवद्गीतासूमपि संस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवद्ज्ञानयोगो नाम सप्तमोऽध्यायः। ओम हरिः। प्रिय दोस्तों नमस्कार। आज हम आपको इस वीडियो में भगवद गीता के 15वें अध्याय को सुनाने का प्रयास कर रहे हैं। तो चलिए हम भगवद गीता के 15वें अध्याय, जिसका नाम है पुरुषोत्तम योग, इसे हम ध्यान से भगवान श्री कृष्ण को याद करते हुए मन से सुनिए। श्री भगवान उवाच ऊर्ध्वमूलः मधं शाखं स्वत्थं प्राहुरव्यव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रतिताश्च शाखा गुणप्रवृद्धा विषयः प्रवालः अधश्च मूल्याननुसन्ततानि कर्मानुबन्धिनि मनुष्यलोके न रूपमस्येह तथोपलभ्ये नान्तो न चादिर्न च सम्प्रतिष्ठा अस्वस्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निर्वन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसिता पुराणे निर्मानमोहाजितसङ्गदोषा आध्यात्मनित्या निवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर्गच्छन्तमूढा पदमव्ययं तत् न तब्धाशयते सूर्यो न शशाङ्को न पावकः यद्दात्वा न निर्वन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोतं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्त्योऽप्यकृतात्मानो नैनं पश्यन्त्यतेजसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो वृद्धिमामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यत्रं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषत्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्यः बिभर्त्यव्यय ईश्वरः यस्माच्छर्मतीतोऽहं क्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघम् एतद्बुद्ध्वा बुद्धिमान् स
यात्कृत्कृत्यस्य भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तमयोगो नाम पञ्चमदशोऽध्यायः। हरिः ओम्। अथ श्री नारायण कवच राजोवाच। यया गुप्तसहस्राक्षः सवाहन रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकम्। कथः तथा यिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करं न्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृद ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत्। वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं मस्त्रमिहुदिक्षि मन्त्रमूर्धिर्भवेदबुधः। सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतु मत्स्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्टयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः
देवोपराह्ने मधुहो ग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एको वतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिंगे निस्पिंढि निस्पिंढ भजिद प्रियाशी कुष्माण्डवैनायक यक्षरक्षो भूतग्रहाचूर्ण चूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रघोरदृष्टिन् दरेन्द्र विद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चर्मञ्च चन्द्र छायद्विषामन् द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दो मयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धिन्द्रियः मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्नीदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाह्व स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च कृतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् इति श्रीनारायणकवचं सम्पूर्णम्। गजेन्द्रमोक्ष श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्
श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय धीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात् परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न चतुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिसोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः
नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमस ह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीव्यासकृतपितृस्तोत्रम् जाबालिरुवाच गुरुन्वद्महाभाग वेदव्यास जगद्गुरु गुरुणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पिन्तु ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृतः पत्न्यः पितामहादीनां तथैव गुरुवः स्मृतः एतुषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति यत्नातु पितरं यस्तु क्रियत्पुण्यं च कारयेत् स तप्तपुण्यफलं कोटि गुणमाप्नोत्यसंशयः शृण्वक्षेः पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवं येन तुष्टाव पितरं सतम् श्रीरुचिकृतपितृस्तोत्रम् रुचिरुवाच अर्चितानाममूर्तानां पितॄणां दिव्यतेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तां नमस्यामि कामदां मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा ता नमस्याम्यहं सर्वान् पितॄनप्सु दधावपि नक्षत्राणां ग्रहाणां च वायज्ञोर्नभसस्तथा द्यावापृथिभ्योस्ततथा ता नमस्यामि कृताञ्जलि देवर्षीणां जनिन्त्रिश्च सर्वलोकनमस्कृताम् अक्षयस्य सदा दात्रीं नमस्याहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारानपि त्रिगणान् योगमूर्तिधरास्तथा नमस्यामि सदा सोमं पितरं जागतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि प्रीतानहम् अग्निसोममयं विश्वं यत् एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यः यतमानसः
नमो नमो नमस्ते मे प्रसीदन्तु स्वधा भुजः। श्रीब्रह्माकृतं पितृस्तोत्रम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षम्मिणे सुखाय सुखदाय च दुर्लभं मानुषमेदं ये लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थं स्नानं तपोहोम जयादितस्य दर्शनं महागुरोश्च गुरुवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तत्त्वान् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं नानापकर्मं कृत्यापि यस्तोति पितरं सुतः स ध्रुवं प्रतिधायैव प्रायश्चितं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माणि यथार्हति। इति ब्रह्माकृतं पितृस्तोत्रं सम्पूर्णम्। स्वधास्तोत्रम्। ब्रह्मोवाच स्वधोच्चारणमात्रेण तीर्थस्नाये भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालस्य तर्पणस्य च। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छाद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां स लभेत् स्वाध्वीं पुत्रं गुणान्वितं। पितॄणां प्राणतुल्यां त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्री देवी च श्राद्धादीनां फलप्रदा। बहिर्गच्छ मन्मनसः पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहीणां वृद्धिहेतवे। नित्या त्वं नित्यस्वरूपासि गुणरूपासि सुव्रते आविर्भावस्थिरो भावः सृष्टो च प्रलये तव। ॐ स्वस्तिश्च नमः स्वाहा स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्देवे षट्प्रशस्ताश्च कर्मिणां पुरासिस्त्वं स्वधा गोपी गोलोके राधिका सखी। घृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। इत्येव मुक्ताश ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा प्रीतिभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिता। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सः स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। इति ब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे ब्रह्माकृतं स्वधास्तोत्रं सम्पूर्णम्। ॐ पितृभ्यो नमः। श्री पितृक्षमा प्रार्थना स्तोत्रम्।
नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामहः पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम् क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवा समाश्रयात् यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमघस्थेभ्यो मम वंशपितामहः। भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुतु मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः।